ಹೇಗಿದ್ದೀರಾ ಸರ್ ನೀವು? मम आरोग्यं सम्यक् अस्ति अधुना, चिन्ता नास्ति। अस्तु, तर्हि मङ्गलश्लोकपुरस्सरं पाठस्य आरम्भं कुर्मः। अस्माभिः आदौ किं पठनीयम्? मम परिचयग्रन्थः कुत्र स्थापितः? एकवारं क्षम्यतां, परिचयग्रन्थम् आनयामि। आम्, ग्रन्थः आनीतः मया। अधुना चतुर्थः पाठः प्रचलति। अस्तु अस्तु, एकवारं मङ्गलश्लोकं वदामि। ॐ वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। मन्नाथ श्री जगन्नाथो मद्गुरु श्री जगद्गुरुः ममात्मा सर्वभूतात्मा तस्मै श्री गुरवे नमः। ओम शांति शांति शांतिः। अस्माकं त्रयस्त्रिंशत्तमः पाठः एषः। परिचयग्रन्थे वयं चतुर्थं पाठं पठामः। तत्र पुनः पेज नंबर 62 भाषाभ्यासः समाप्तः। गतपाठे विधिलिङ्गलकारस्य परस्मैपदिनः धातोः रूपाणि दृष्टानि। पुनश्च आत्मनेपदस्य अपि अभ्यासः कृतः वा तद्दिने? आं महोदय, किञ्चित्। केवलं परस्मैपदस्य एव अभ्यासः कृतः आसीत् वा? किञ्चित् कृतवन्तः महोदय। एवं वा, अस्तु। तदनन्तरं ग्रन्थे अभ्यासभागः अपि समापितः। तदनन्तरं छात्रैः केचन विषयाः प्रतिपादनीयाः। अद्य नागरत्ना भगिनी नास्ति इत्यतः छात्राणां विषयप्रस्तुतिः श्वः भवतु। तं भागम् अधुना अहं त्यजामि। व्यावहारिकशब्दावली शरीरस्य अवयवाः, विशिष्टाः अवयवाः, शरीरस्य अङ्गानि। तर्हि समस्या सुभाषितद्वयं पुनश्च व्यावहारिकशब्दावली इति एते चत्वारः भागाः छात्रैः वक्तव्याः। अहम् अधुना चाटुश्लोकं वदामि। तर्हि चाटुश्लोकं पठति वा राधिका भगिनी? आं महोदय। शालयामि। कन्नड ओद्ಬೇಕಾ महोदय? तत्र केवलं श्लोकं पठ, तदनन्तरम् अर्थस्य कथनम् अहं संस्कृतेन करोमि। आङ्ग्लार्थः कन्नडार्थः तु ग्रन्थे अस्ति एव। क्षालयामि तव पादपङ्कजं नाथ, दारुदृशदोः किम् अन्तरं, मानुषीकरणचूर्णम् अस्ति ते पादयोः इति कथा प्रतीयसि। पुनरेकवारं पठतु। क्षालयामि तव पादपङ्कजं नाथ, दारुदृशदोः किमन्तरं, मानुषीकरणचूर्णम् अस्ति ते पादयोरिति कथा प्रतीयसि। अस्तु, इदानीं रामायणे अहल्या प्रसङ्गः अस्ति। अहल्या इति पतिव्रता नारीषु अन्यतमा अस्ति। अहल्या प्रसङ्गं कः जानाति? अहल्या प्रसङ्गम् अत्र कोऽपि संक्षेपेण संस्कृतेन वक्तुं प्रयत्नं करोति वा?
अहल्या कथां वक्तुम्? मम ध्वनिः श्रूयते किल? ಕೇಳಿಸ್ತಾ ಇದೆ ಸರ್, ಶೃಣೋಮಿ. कः किं भगिनि? अहल्या कथा वक्तव्या. कोऽपि प्रयत्नं कर्तुम् इच्छति वा संस्कृतेन अहल्या कथां वक्तुं? न इच्छामि महोदय। किमर्थं प्रयत्नः क्रियतां, तत्र दोषाः भवन्ति चेदपि चिन्ता मास्तु। संस्कृतेन वाक्यद्वयं वा वाक्यत्रयं वा वक्तव्यं किल, तदा एव किल अभ्यासः। अस्तु तर्हि अहमेव वदामि। अहल्या प्रतिभा भगिनी गौतमऋषेः उच्यताम्। अहल्या ऋषिपत्नी आसीत्। तस्याः पतिः गौतमऋषिः। सः न्यायशास्त्रस्य तत्त्व न्यायशास्त्रस्य प्रतिपादितः प्रवर्तकः इति पदं। प्रवर्तकः नाम the one who promoted and established the prominence of something, तस्य नाम भवति प्रवर्तकः। यः प्रवर्तयति, he made it more famous, made it more established इति। अस्तु महोदय। अहल्या बहु सुन्दरी आसीत्। देवेन्द्रः मोहितः अहल्याः सौन्दर्यं दृष्ट्वा, अतः सः ऋषेः वेषं धृत्वा कुटीरे आगतवान्। सा अहल्या न तस्याः पतिः इति एव मत्वा रेकग्नैस् इति एकं पदम् आवश्यकं वा? रेकग्नैस् इत्युक्ते अभिजानाति। सः अभिजानाति नाम ही रेकग्नैजस्। अभिज्ञातवान्, ही रेकग्नैज्ड। अभिज्ञातवती, शी रेकग्नैज्ड। न अभिज्ञातवती, शी डिड नॉट रेकग्नाइज। अहल्या न अभिज्ञातवती पतिम् इति एव इन्द्रं मत्वा तथैव व्यवहारं कृतवती। ततः प्रमादः अभवत्। पश्चात् यदा गौतम ऋषिः पुनः आगतवान्, सः शापं दत्तवान् अहल्याः, शिला इव भवतु इति। तदनन्तरं शापविमोचनं कथं भवति इत्यपि वदतु भगिनि। सः उक्तवान्, यदा रामः आगच्छति तव शिरस्य उपरि पादं स्थापयति, तदा भवत्याः शापविमोचनं भवति इति वदति। शिरस्य इति मास्तु, शिरस् इति नकारान्तः शब्दः, मनश्शब्दवत्, अतः शिरसः उपरि। अस्तु महोदय। शिरसः उपरि पादं स्थापयति चेत् भवत्याः शापविमोचनं भवति इति वदति। अनन्तरकाले किं भवति यदा साक्षात् श्रीरामः आगच्छति? श्रीरामलक्ष्मणौ विश्वामित्र ऋषेः सह ऋषिणा सह तस्य यज्ञरक्षणार्थं यदि वनम् आगतौ, तदा अहल्यायाः शिलां दृष्ट्वा रामः पृच्छति, विश्वामित्रः वदति, कथां वदति,
किं किम् अभवत् इति कथं तस्याः शापविमोचनं भवति इति अपि सः उपायं वदति। तदा रामः अहल्याः शिरसः उपरि पादं स्थापयित्वा तस्याः शापविमोचनं करोति। उत्तमम्। एकनिमिषं, सर्वैः अभिनन्दनं कर्तव्यं यत् प्रतिभा भगिनी उत्तमरीत्या सरलसंस्कृतवाक्यैः कथाम् उक्तवती इति। सर्वे अङ्गीकुर्वन्ति वा? आम् महोदय, आम् महोदय, प्रतिभा ತುಂಬಾ ಚೆನ್ನಾಗಿ ಹೇಳಿದ್ರಿ. सम्यक् पाठयति। सम्यक्। रामायणे अहल्या कथा कुत्र आगच्छति इति कोऽपि जानाति वा? अरण्यकाण्ड। अरण्यकाण्ड वा? कुत्रचित् तत्र बालकाण्डे अयोध्याकाण्ड इति मन्ये महोदय। एकनिमिषं, बालकाण्डे एव अस्ति इत्यपि अत्र अस्ति। किमर्थमत्र साक्षात् अयोध्याकाण्डे इति प्रायः बालकाण्डे कुत्रचित् संक्षेपेण अस्ति इति मन्ये। अस्तु, तद्भवतु। इदानीम् अनुवर्तनं कुर्मः। इदानीम् अत्र श्लोके किम् अस्ति? ग्रन्थे कः प्रसङ्गः अस्ति? अहं किमर्थम् अहल्या कथां वदतु इति उक्तवान्? कः सम्बन्धः? अस्माकं परिचयग्रन्थे एकः श्लोकः, चाटुश्लोकः, राधिका भगिनी सा तं चाटुश्लोकं पठितवती। तदनन्तरं प्रतिभा भगिनी रामायणतः अहल्या कथाम् उक्तवती। अनयोः मध्ये कः सम्बन्धः अस्ति? अस्तु, तत् सम्बन्धं पश्यामः अधुना। अत्र श्लोके कः प्रसङ्गः इत्युक्ते गुहः निषादाधिपतिः, निषाधराजः, निषाध जनतायाः राजा, सः एव रामलक्ष्मणसीताः नदीं तारयति, गङ्गानदीं तारयति। तदा इदानीं रामः, लक्ष्मणः, सीता च इति एते त्रयः अपि जनाः नौकायाम् उपवेशनं कुर्युः। तर्हि रामः एव सर्वेषाम् अपेक्षया ज्येष्ठः अस्ति, अतः रामः एव प्रप्रथमतया नौकायां पादन्यासं कुर्यात्। तदा गुहः भीतः भवति, यतोहि तावता कालेन एषः गुहः अहल्या कथां जानाति स्म। अतः गुहस्य मनसि भीतिः उत्पद्यते। का भीतिः? अहो, एषः श्रीरामः, न जानामि तस्य पादं किं स्पृशति चेत् तद्वस्तु केन रूपेण परिवर्तनं भवति इति महत् भयम्। तत्र वने यदा श्रीरामः शिलां स्पृष्टवान् तदा सा शिला नारीरूपेण परिवर्तिता अभवत्। यदि श्रीरामः तस्य पादाङ्गुष्ठेन, बिग टो, पादस्य अंगुष्ठः, पादाङ्गुष्ठेन अपि यदि श्रीरामः मम नौकां स्पृशति तर्हि तेन यदि मम नौका स्त्रीरूपेण परिवर्तिता भवति चेत् तर्हि महती हानिः एव। कथं हानिः इत्युक्ते इदानीं तरणं तारणं मीन्स टू क्रॉस ओवर, टू मेक अदर्स क्रॉस ओवर।
ನದೀ ತಾರಣಂ, ನದ್ಯಾಹ ತಾರಣಂ ಏವ ಗುಹಸ್ಯ ಜೀವಿಕಾ. ಜೀವಿಕಾ ನಾಮ ಧನಾರ್ಜನಾರ್ಥಂ ವೃತ್ತಿಃ. ಸಹ ತಾಮೇವ ವೃತ್ತಿಂ ಕರೋತಿ, ಜನಾನ್ ತಾರಯತಿ, ತಸ್ಮಾತ್ ಸಹ ಧನಾರ್ಜನಂ ಕರೋತಿ. इदानीं यदि सा नौका नष्टा भवति तर्हि गुहस्य जीविकार्थं न कोऽपि उपायः, अतः सः धनहीनः भवति. तर्हि कथं कुटुम्बस्य पोषणम् इत्यादिकं तत् सर्वं कष्टाय भवति. पुनः गृहे तु एका गृहिणी अस्ति एव. इदानीं यदि नौका अपि परिवर्तिता भूत्वा नारी भवति चेत् तां नारीं यदि सः गृहं नयति चेत् तर्हि तत्र कोलाहलः, युद्धमेव भवेत्. यतोहि गृहिणी गुहं पृच्छेत्, का एषा नूतना नारी, का एषा नूतना भार्या, कथम् एषा तव जीवने आयाता इति तत्र किं समाधानं वक्तव्यं भवति गुहेन. अतः एषः गुहः अतीव भयभीतः भवति. अतः एषः किं करोति, गुहः एकम् उपायं चिन्तयति. अहम् आदौ तव पादप्रक्षालनं करोमि, अहम् आदौ तव पादप्रक्षालनं करोमि. तदा पादे पादे ये रेणवः सन्ति, रेणुः, रेणुः नाम धूलिः, चूर्णं, पौडर्, डस्ट्, ये रेणवः सन्ति तेषां क्षालनं भवति, पादः परिशुद्धः भवति. तदनन्तरं यदा श्रीरामः मम नौकां पादेन स्पृशति चेत् किमपि न भवेत् इति गुहस्य किं श्रद्धा वर्तते. अनेन व्याजेन, अनेन एक्स्क्यूस् माध्यमेन सः श्रीरामस्य पादप्रक्षालनस्य सौभाग्यं सम्पादयति. अत्र श्लोके किम् उक्तं, हे नाथ, हे श्रीरामचन्द्र, अहं गुहः, अहं तव पादपङ्कजं कमलचरणं क्षालयामि, प्रक्षालयामि, शुद्धीकरोमि. दारु दृषदोः किम् अन्तरं, दारु, दारु नाम काष्ठं, काष्ठं नाम वुड्. नौका दारुणा निर्मिता भवति, इट् इस् मेड् अप् आफ् वुड्, द बोट् इस् मेड् अप् आफ् वुड्. दृषद्, दृषद् इति स्त्रीलिङ्गं पदं. दृषद् इति पदस्य अर्थः अस्ति शिला, पाषाणः. दारुदृषदोः किं, दारुदृषदोः षष्ठी विभक्तिः द्विवचनं. दारुदृषदोः किम् अन्तरं, किम् अन्तरं, कः व्यत्यासः, कः भेदः, ಏನ್ ಡಿಫರೆನ್ಸ್ ಇದೆ ಎರಡರ ಮಧ್ಯೆ. ನೀವು if you were able to touch a stone and convert it to a woman, then wood is so easy for you. ಮಾನುಷೀಕರಣ, ಮಾನುಷೀಕರಣಂ, ಮಾನುಷೀಕರಣ ಚೂರ್ಣಂ ಅಸ್ತಿ ತೇ ಪಾದಯೋಃ. ನಿಮ್ಮ ಪಾದ ಧೂಳಿಯಲ್ಲಿ ಎಷ್ಟು ಮಹಿಮೆ ಇದೆ. ಪಾದ ಧೂಳಿ ಏನ್ ಶಕ್ತಿ, ಆ ಪಾದ ಧೂಳಿಯಿಂದ ದೃಷದ್ ಶಿಲಾ ಪಾಷಾಣಃ ಅಪಿ ಮಾನುಷಃ ಸಂಜಾತಃ, ಮನುಷ್ಯಃ ಸಂಜಾತಃ, ನಾರಿ ಸಂಜಾತ. ಆ ಧೂಳಿದು ಅಷ್ಟು ಶಕ್ತಿ ಇದೆ. ಮಾನುಷೀಕರಣ ಚೂರ್ಣಂ ಅಸ್ತಿ, ಕುತ್ರ ಅಸ್ತಿ, ತೇ ತವ ಪಾದಯೋಃ ಚರಣಯೋಃ ಇತಿ ಕಥಾ ಪ್ರಥೀಯಸಿ, ಇತಿ ಕಥಾ ವಿಶ್ರುತಾ ಅಸ್ತಿ, ಪ್ರಖ್ಯಾತಾ ಅಸ್ತಿ. ಅತಃ ಅಹಂ ಆದೌ ತವ ಪಾದ ಪಂಕಜಂ ಕ್ಷಾಲಯಾಮಿ. ವಸ್ತುತಃ ಇದನ್ನೇನಕ್ಕೆ ಚಾಟು ಶ್ಲೋಕದಲ್ಲಿ ಬರೆದ್ರು ಅಂದ್ರೆ, ಒಂದು ಭಕ್ತ ಯಾವುದೋ ಒಂದು ರೀತಿಯಲ್ಲಿ ಪರಮಾತ್ಮ ಪರಮೇಶ್ವರ ಅವತಾರ ಪುರುಷ ಶ್ರೀ ರಾಮಚಂದ್ರನ ಪಾದ ಸ್ಪರ್ಶ ಮಾಡಬೇಕು ಅಂತ ಆಶಿಸ್ತಾ ಇದ್ದಾನೆ. ಅದೇ ಒಂದು ಭಾವ ಡೈರೆಕ್ಟ್ ಆಗಿ ಕೇಳಿದ್ರೆ ಒಂದು ರೀತಿ, ಸ್ವಾಮಿ ನಾನು ನಿಮ್ಮ ಪಾದ ಪೂಜೆಯನ್ನು
ಮಾಡಬಹುದಾ, ಮೇ ಐ ವಾಶ್ ಯುವರ್ ಫೀಟ್ ಅನ್ನೋದು ಒಂದು ನೇರವಾಗಿ ಕೇಳುವುದು ರೀತಿ. ಇನ್ನೊಂದು ರೀತಿ ಅಂದ್ರೆ, ನನಗ್ ಗೊತ್ತು ಸ್ವಾಮಿ ನಿಮ್ಮ ಪಾದ ಧೂಳಿಯ ಮಹಿಮೆ, ಆ ಪಾದ ಧೂಳಿನಿಂದ ಒಂದು ಕಲ್ಲು ನಾರಿ ಆಯ್ತು, ನನ್ಗೆ ಆ ತರ ಕಷ್ಟ ಬೇಡ ಸ್ವಾಮಿ, ಅದಕ್ಕೋಸ್ಕರ ನಿಮ್ಮ ಪಾದ ಪ್ರಕ್ಷಾಳನ ಮಾಡಿದ ನಂತರ ನಿಮ್ಮನ್ನ ನನ್ನ ನೌಕಾದಲ್ಲಿ ಕೂರಿಸ್ತೀನಿ ಅಂತ. ಶ್ರೀರಾಮ ವಾಸ್ ವೆರಿ ಟಚ್ಡ್ ಬೈ ಗುಹ ಅಂಡ್ ಹಿ ವೆರಿ ರೆಡಿಲಿ ಆಫರ್ಡ್. ನೇರವಾಗಿ ಕೇಳೋದೊಂದು, ಒಂದು ಸುಂದರವಾದ ರೀತಿಯಲ್ಲಿ ಕೇಳೋದು ಇನ್ನೊಂದು ಅಂತ. ಅದಕ್ಕೋಸ್ಕರ ಇದನ್ನ ಚಾಟು ಶ್ಲೋಕ ಇತ್ಯುಕ್ತೆ ಒಂದು ಇಂಟೆಲಿಜೆನ್ಸ್ ಯೂಸ್ ಮಾಡಿ ಹೇಳೋದನ್ನ ಚಾಟು ಶ್ಲೋಕ ಅಂತ ಹೇಳ್ತೀವಿ. ಸರ್ವೈಹಿ ಅವಗತಂ ವಾ? अत्र भक्तिभावः अस्ति. गुहः श्रीरामचन्द्रस्य महत्त्वं, श्रीरामचन्द्रपादयोः महत्त्वमपि जानाति. पुनश्च सः बहु आकाङ्क्षते स्म यत् सः श्रीरामस्य पादस्पर्शं सः कुर्यात् इति तस्य मनसि उत्कटेच्छा आसीत् इत्यतः एवं किं सुन्दररूपेण एवं सः प्रार्थनां करोति. अस्तु, इदानीम् अग्रे गच्छामः. महोदय, एकः संशयः. चाटुश्लोकः किमर्थम् अस्य स्ट्रक्चर् भिन्नः अस्ति? अन्यः चाटुश्लोकः अनुष्टुप् छन्दः नास्ति किल? किम्? अत्र अनुष्टुप् छन्दसि नास्ति. प्रायः अत्र अपरं छन्दः अस्ति इति अहं चिन्तयामि. किन्तु किं तत् अपरं छन्दः इति न जानामि. भवती पृष्टवती इति प्रयत्नं कुर्मः. अत्र किं छन्दः अस्ति इति मम स्क्रीन् दृश्यते वा? IIT website check meter of Sanskrit shloka. अत्र एकं जालस्थानम् अस्ति. अत्र टेक्स्ट् अत्र लिखामः चेत् किं छन्दः अस्ति इति वर्स् मोड्. अतः अत्र क्षालयामि तव पादपङ्कजं नाथ दारु दृशदोः किमन्तरम् इति मानुषी करण चूर्णमस्ति ते पादयो रीति कथा प्रथीयसि. अधुना प्रयत्नं कुर्मः. ऐडेंटिफै. रथोद्धता इति अस्य छन्दसः नाम. दृश्यते वा? रथोद्धता. अस्तु. रथोद्धता एवं भवति. अत्र 12 अक्षराणि. क्षालयामि तव पाद पंकजम् इति 11. नाथ दारु दृशदोः किमन्तरम् इति 11. मानुषी करण चूर्णमस्ति ते 11. पादयोरिति कथा प्रतीयसि 11. अत्र त्रिष्टुप् छन्दसि जातिः अस्ति त्रिष्टुप्. तत्र पुनः रथोद्धता. यथा रथस्य गमने कश्चन शब्दः आयाति, प्रायः तादृशः शब्दः अस्मिन् छन्दसि लक्षितः अस्ति. अतः अस्य छन्दसः नाम रथोद्धता इति अस्ति. अस्तु, धन्यवादः. उत्तमः प्रश्नः. अनेन प्रश्नेन वयं नूतनं ज्ञानमपि प्राप्तवन्तः. अस्तु, इतोपि
प्रश्नः अस्ति वा? तर्हि कुत्र कुत्र आं पृच्छतु भगिनि। कथा प्रथीयसि अत्र प्रथीयसि शब्दस्य संस्कारः किं भवति? प्रथीयान् ईयस् ईयट् तत्र कश्चन प्रत्ययः अस्ति। कोशे एकवारं पश्यामः। प्रतीयस् प्रतीयस् इति न प्रतीयसि इत्येव अत्र लक्ष्यते। प्रतीयसि साक्षात् अत्र दृष्टं वा? मास्तु। प्रतीयस् इति पश्यामः। अतिशयवाद पृथु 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 इति मूलशब्दः। पृथु इति मूलशब्दः। पृथु शब्दात् एव पृथ्वी पृथिवी इत्युक्ते एक्स्पान्शन् इति अर्थः। तस्मात् ईयसुन् इति कश्चन प्रत्ययः अस्ति। अस्य प्रत्ययस्य योजनेन प्रतीयान् प्रतीयसी इति रूपाणि सिद्ध्यन्ति। इत्युक्ते वेल् नोन्, लार्ज्लि नोन्, सर्वैः एषा कथा ज्ञायते इति अर्थः। तत्र मूल नामपदम् अस्ति पृथु। तदनन्तरम् अत्र तद्धितप्रत्ययः इति अहं चिन्तयामि। तद्धितप्रत्ययः नाम दोस् प्रत्ययस् विच् आर् एडेड् टु नामशब्दाः। तद्धितप्रत्ययाः नामशब्देभ्यः विधीयन्ते। तेषु ईयसुन् इति अपि कश्चन प्रत्ययः। ईयसुन् तर्हि अष्टाध्यायी मध्ये तत्र ईयसुन् प्रत्ययः ईयसुन् प्रत्ययः कुत्र भवति इति एकवारं द्रष्टव्यम्। ईयसुन् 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 अत्र अस्ति। अतिशयाने अतिशयः अतिशयार्थे ಹೆಚ್ಚವಾಗಿ ಅಂತ ಹೇಳುವುದಕ್ಕೆ इदानीं कश्चन पटुः अस्ति। पटीयान् पटुः नाम क्रीडापटुः इत्युक्ते सः क्रीडति इति। पटुतरः नाम इतोपि उत्तमतया तस्य तस्मिन् कार्ये पाटवम् अस्ति इति। अथवा पटीयान् इत्यत्र ईयसुन् प्रत्ययः। तथैव अत्रापि स्त्रीलिङ्गे प्रतीयसि इति। फेमस् अतिशयः नाम ಹೆಚ್ಚಾಗಿ ಅಂತ इति अर्थः। अत्र किञ्चित् अवगतं वा? आं महोदय। अस्तु, तर्हि अग्रे गच्छामः। किमस्ति अस्माकं ग्रन्थे? अत्र पदसङ्ग्रहः अस्ति। पदसङ्ग्रहभागम् अधुना त्यजामः। अनन्तरं कदाचित् काव्यकथा। अस्तु, रूपालक्ष्मी भगिनी काव्यकथाभागं पठतु। पेज् नम्बर् 70 इति आङ्ग्लग्रन्थे। बालकः रघुः दिने दिने प्रवृद्धः। सः सम्यक् एव। रघुदेवेन्द्रयोः युद्धं। बालकः रघुः दिने दिने प्रवृद्धः। सः योगं शिक्षणं योग्यं नाम उचितम् इति। सः योग्यं शिक्षणम् अपि प्राप्तवान्। तस्य विवाहः अपि सम्पन्नः। दिलीपः राज्यभारं लघुं कर्तुम् अपेक्षितवान्। अतः सः रघुकुमारस्य पट्टाभिषेकं कृतवान्। ततः 100 अश्वमेधयागां कर्तुं संकल्पितवान्। यागान् किल, द्वितीया विभक्तिः बहुवचनम्। अश्वमेधयागान् कर्तुं संकल्पितवान्। 100 अश्वमेधैः
देवेन्द्रपदवी लभ्यते. देवेन्द्र पदवी, पदवी नाम स्थानं, पदं, पोजिशन्. देवेन्द्र पदवी, ओके. देवेन्द्र पदवी लभ्यते. दिलीपेन अश्वमेधयागाय यागाश्वाः प्रेषिताः. अश्वानां रक्षणाय रघुः गतः. 1900 यागाः निर्विघ्नाः जाताः. अन्तिमस्य यागस्य अश्वः प्रेषितः. धनुर्धराः रक्षकाः आसन्. परन्तु देवेन्द्रः तत्र आगतः. सः गुप्तशरीरं धृतवान्, अश्वम् अपहृतवान्. रघुराजस्य सैन्यम् आश्चर्यचकितम् अभवत्. किं कर्तव्यम् इति न ज्ञातम्. पर्याप्तं. पुनः एतं भागं सर्वे अवलोकयन्तु. मनसि पुनरेकवारं वाक्यशः पठन्तु. एकैकमपि वाक्यं सम्यक् अवगच्छन्तु. यत्र कुत्रापि प्रश्नः अस्ति चेत् अन्म्यूट् कृत्वा साक्षात् पृच्छन्तु. महोदय, प्रवृद्धः शब्दस्य त प्रत्ययः भवति वा? तत्र मूलधातुः अस्ति वर्धते. वर्धते. इदानीम् ओल्ड् मैन् इत्यस्य कृते संस्कृते किं पदं प्रयुज्यते? ओल्ड् मैन्, ओल्ड् वुमेन्. वृद्धः, वृद्धः, वृद्धा. वर्ध धातुः क्त प्रत्ययः वृद्धः. तत्र स्त्रीलिङ्गे वृद्धा. प्रवर्धनं. प्रवर्धनं नाम टु ग्रो. तत्त्वबोधः इति भगवत्पादैः शङ्कराचार्यैः रचितः कश्चन ग्रन्थः. तत्त्वबोधः इति एकवारं तत्र दर्शयामि. अन्ये पठनं कुर्वन्तु. तावता एतत् एकं दर्शयामि. तत्त्वबोधः. अत्र स्थूलशरीरं किम् इति प्रश्नः दृश्यते वा? स्थूलशरीरं किम्? अस्तु. तर्हि स्थूलशरीरं नाम किम् इत्युक्ते साक्षात् भगवत्पादैः आदिशङ्कराचार्यैः रचितः अयं सरलतमः ग्रन्थः अस्ति. ये अद्वैतवेदान्ते प्रवेष्टुकामाः सन्ति ते प्रप्रथमतया इममेव ग्रन्थं पठन्ति. तत्त्वबोधः. अत्र बहवः प्रश्नोत्तररूपेण एव अस्मिन् ग्रन्थे सर्वाणि वाक्यानि रचितानि सन्ति. कश्चन प्रश्नः भवति, प्रश्नस्य स्थापनमपि भगवत्पादाः एव कुर्वन्ति, उत्तराणि अपि भगवत्पादाः एव लिखन्ति. स्थूलशरीरं किं? पञ्चीकृत पञ्चमहाभूतैः कृतं सत्कर्मजन्यं सुख दुःखादि भोगायतनं शरीरम्. अस्य शरीरस्य कीदृशी गतिः? What is the journey of the shariram? Asti, it comes into existence, means the conceptualization of the shariram in the matuh jatare. Jayate, janma prapnoti, vardhate, it grows. Viparinamate, it undergoes so many changes from boyhood to youth to adulthood to like that. Apakshiyate, then slowly as we approach old age, there is what is it? There is reducing of functionalities. Kan kansalla, kivi seriyak kelsalla, nidde seriyak baralla,
ಓಡಕ್ಕಾಗಲ್ಲ, ಬೆನ್ನು ನೋವುತ್ತೆ, ಕೆಳಗಡೆ ಕೂತಕ್ಕಾಗಲ್ಲ. So all these deficiencies start setting in. Then vinashyati, then it gets destroyed. So vardhate means to grow. प्रवृद्धः इति पदं दृष्ट्वा अहम् एतां पङ्क्तिं स्मृतवान्. अतः शरीरस्य षड्भावविकारः इति उच्यते. षड्विकारवत् एतत् स्थूलशरीरम्. अत्र अन्तिमं पदमस्ति. So it undergoes 6 major changes. Asti coming into existence, jayate taking birth, vardhate to grow, viparinamate to undergo changes, apakshiyate slowly gets reduced in its faculties, vinashyati. षड्विकारवत् एतत् स्थूल शरीरम. So vardhate nama to grow इति अर्थः. प्रश्नः अन्यः, मम उत्तरं इतोपि अन्यत् एव. भवती केवलं पदस्य संस्कारं पृष्टवती, अहं तत्त्वबोधमपि उक्तवान्. अस्तु, क्षम्यताम्. चिन्ता मास्तु महोदय, सम्यक्. अस्तु, इदानीं तत्र दिने दिने, दिने दिने नाम कः अर्थः? आङ्ग्लभाषया वा, संस्कृतभाषया वा, कन्नडभाषया वा वदतु, चिन्ता नास्ति. डे बै डे, डे बै डे, प्रतिदिनं. प्रतिदिनं. प्रतिदिनं is same as dine dine. So if I tell prati gruham, what do I mean? Gruhe gruhe. Prati balakam, it can mean balake balake. So when I add prati, then the vibhakti gets disappeared. Prati dinam. But what I can mean prathama balakah balakah prati balakam, balakam balakam prati balakam, balakena balakena prati balakam, balakaya balakaya prati balakam, prati balakam chakaleham dadatu, balakaya balakaya chakaleham dadatu, balakat balakat prati balakam, प्रतिबालकं पुस्तकं गृह्णातु, बालकात् बालकात् पुस्तकं गृह्णातु, बालकस्य बालकस्य प्रतिबालकं नाम पृच्छतु, बालकस्य बालकस्य नाम पृच्छतु, प्रतिबालकं प्रतिबालकं आनन्दः अभवत्, बालके बालके आनन्दः अभवत्. So when we say pratibalakam, the underlying meaning can be any of the 7 vibhaktis. Based on the context, we have to understand which vibhakti. Here he has not used pratidinam, instead he has used directly the vigraha vakyam, dine dine. Pratibalakam, pratidinam, pratigruham will become avyayam. When we add prati, it will become an avyayam. Okay, good. ಅದೇ ಅವ್ಯಯ ಆದ್ರೆ 3 ಲಿಂಗಕ್ಕೂ ಒಂದೇ ಬರ್ತದಲ್ಲ, ಇದು ಸ್ತ್ರೀಲಿಂಗಕ್ಕೆ ಚೇಂಜ್ ಆಗ್ತದಾ? नैव, अव्ययं नाम तस्य रूपान्तरं न भवति. 3 लिङ्गेषु समानं रूपं, प्रतिबालकम् इत्येव रूपं भवति. मम एकः संशयः अस्ति. तत्र प्रथमं, द्वितीयं, तृतीयं, चतुर्थं, पञ्चमं वाक्यं किमस्ति? पञ्चमं वाक्यं अतः सः रघुकुमारस्य पट्टाभिषेकं कृतवान्. षष्ठं वाक्यम्, अग्रिमं वाक्यं. ततः 100 अश्वमेधयागान् कर्तुं सङ्कल्पितवान्. महोदय, शतभिः अಲ್ಲ, शतभिः अश्वमेधैः. सः एव मम प्रश्नः. ततः 100 अश्वमेधयागान् इति अस्ति. अश्वमेधयागान् इति तत्र किं वचनम् अस्ति? वचनं बहुवचनं. विभक्ति. द्वितीया विभक्ति बहुवचनं. 100 तत्र किं वचनं, का विभक्तिः? एकवचनं.
एकवचनम् अस्ति कथं महोदय संख्या अल्वा ಅದು किमर्थम् एकवचनं किमर्थं शतम् इत्युक्ते 100 किन्तु एकवचनं कथं ಸರ್ವ ಅನ್ನೋ ತರನ ಸರ್ ಅದು ಶತಂ ಅಂದ್ರೆ 100 ಅಂತಾನೆ ಹೆಸರು 100 ಅಂತಾನೆ ಅರ್ಥ ಅಲ್ಲ ಅದು ಸರ್ವ ಅನ್ನೋ ಅದನ್ನು ಬಹುವಚನದಲ್ಲಿ ಇದ್ರೂನು ಅದನ್ನ ಈ ತರ ಪ್ರಯೋಗ ಮಾಡ್ತೀವಿ ಸಂಖ್ಯಾವಾಚಕದಲ್ಲಿ ಶತಂ ಶತಂ ಅಂತ ಹೇಳಿ ದ್ವಿತೀಯ ಭಕ್ತಿ ಪ್ರಥಮ ಭಕ್ತಿ ಇಲ್ಲಿ ಶತಂ ಅನ್ನೋದು ಅರ್ಥ 100 ಇರ್ಬೋದು ಬಟ್ ಶತಂ ಅನ್ನೋ ಶಬ್ದಕ್ಕೆ ಏಕವಚನದಲ್ಲೇ ರೂಪಗಳಿದೆ ಶತಮಿತಿ ಶಬ್ದಸ್ಯ ರೂಪಾಣಿ ಏಕವಚನೆ ಏವ ಭವಂತಿ इति अत्र अस्माकम् अवधानं भवति अहं स्क्रीन् शेर् पुनः करोमि शतशब्दं दर्शयामि अरे शतम् इति नास्ति वा ओ अत्र नास्ति तर्हि अपरं जालस्थानम् उद्घाटयामि क्षम्यतां संस्कृत अभ्यास मास्तु रूपाणि रूपाणि संख्यापदानि अत्र संख्यापदानां सर्वाणि शब्दरूपाणि अस्मिन् जालस्थाने संगृहीतानि सन्ति तर्हि शतं 100 शत अत्र अस्ति पश्यन्तु एकवचने एव अस्ति शतं शतं शतेन शताय शतात् शतस्य शते द्विवचने बहुवचने शतशब्दस्य रूपाणि न सन्ति नित्यम् एकवचनान्तं पदम् एतत् तत्र विशेषणभावः अस्ति अतः शतम् अश्वमेधयागान् तत्र द्वितीया विभक्तिः शतं शतम् अश्वमेधयागान् अग्रिमे वाक्ये किम् अस्ति शतेन अश्वमेधैः तत्र तृतीया विभक्तिः शतेन अश्वमेधैः इति बहुवचनं किन्तु शतशब्दस्य बहुवचनरूपं नास्ति एव अतः शतेन समाना विभक्तिः बहुवचनान्तं रूपं नास्ति इत्यतः एकवचनान्तस्य रूपस्य एव प्रयोगः कृतः अवगतं वा ईदृशः संख्यावाचकः शब्दः अन्यः अपि अस्ति वा आमामां सत्यम् अस्ति दर्शयामि उत्तमः प्रश्नः सूचिः इत्यत्र गच्छामः इदानीं विंशतिः इति अत्र अस्ति किल विंशति पदं पश्यामः विंशतिः इति 20 किन्तु एकवचने एव सन्ति रूपाणि मतिशब्दवत् मतिः मतिं मत्या मत्यै मत्याः मत्याः मत्यां विंशतिः विंशतिं विंशत्या एकवचनान्तानि एव रूपाणि सन्ति पुनः तुलना इति अत्र एकः विकल्पः अस्ति तुलना न शक्यते अस्तु इदानीं 30 शब्दं दर्शयामि 30 कुत्र अस्ति अत्र अस्ति 30 अपि एकवचनम् एव द्विवचनं नास्ति बहुवचनं नास्ति पुनः कामपि संख्यां वदतु भवती एव कामपि संख्यां वदतु पश्यामः तस्य रूपाणि एवमेव 31 दर्शयतु महोदय यदि 31 तथैव 31 तत्र एण्डिङ्ग् अन्तिमभागे यदस्ति 30 यदि एकवचने एव अस्ति तर्हि 31 32 33 एतानि सर्वाणि अपि एकवचने एव भवन्ति यतोहि एण्डिङ्ग् 30 एकवचने अस्ति अस्तु एकादशः एकादश पश्यामः आदौ दश इत्यस्य पश्यामः रूपाणि दशं शब्दः दश इति बहुवचने अस्ति दश दशभिः दशभिः दशभ्यः दशभ्यः दशानां दशसु एकादश इति पश्यामः अधुना एकादशन् शब्दः दशन् शब्दः बहुवचने अस्ति अतः ये शब्दाः दशशब्देन
योजिताः भवन्ति, युक्ताः भवन्ति, ते शब्दाः अपि बहुवचने एव भवन्ति। अस्तु। अन्या कापि संख्या द्रष्टव्या वा? इदानीं 24 चतुर्विंशत्, यथा 30, 24, 40, 50, 60, 70, 90 एतानि सर्वाणि पदानि एकवचने एव सन्ति। अस्तु। तर्हि इदानीं सहस्रं पश्यामः वा? सहस्रम् एकवचनं, सहस्रेण, सहस्राय, फलशब्दवत्, फलं, फलं, फलेन, फलाय, फलात्, फलस्य, फले, नपुंसकलिङ्गम्। पुनः कोटिशब्दं पश्यामः वा? कोटिः, कोटिः, कोटिः इति स्त्रीलिङ्गपदं, मतिशब्दवत्, विंशतिशब्दवत्। तर्हि अत्र कोटिः जनाः सन्ति। जनाः इति पुल्लिङ्गपदं, कोटिशब्दः नित्यस्त्रीलिङ्गपदं, किन्तु एकवचनं, जनाः बहुवचनम्। अत्र कोटिः जनाः सन्ति। भोः पुत्र, तत्र कोटिं जनान् पश्यतु, कोटिं जनान् पश्यतु। इति वाक्यप्रयोगः, सरलवाक्यप्रयोगः। लक्षशब्दं पश्यामः। लक्ष, लक्षं नपुंसकलिङ्गम् अस्ति एतत् पदम्। तर्हि बहुवचने बहु किञ्चिदेव संख्या न्यूनाः शब्दाः। प्रायः बहुवचने 10 तः 19 पर्यन्तं। कदा आरभ्य इत्युक्ते एकशब्दः एकवचने एव भवति, द्विशब्दः द्विवचने एव भवति, त्रिशब्दः, चतुर्शब्दः, पञ्चन् शब्दः, षष्, सप्तन्, अष्टन्, नवन्, दशन्, नवदशन् इति पर्यन्तं बहुवचने। तदनन्तरं पुनः एकवचने 20 इत्यारभ्य लक्षं वा भवतु, सहस्रं वा भवतु, कोटिः वा भवतु, 20 इत्यारभ्य सर्वेषां संख्यावाचक शब्दानां वचनम् एकवचनम् एव अस्ति इति व्यवस्था। संख्याशब्दानां विषये संस्कृतभाषायाम् एषा व्यवस्था वर्तते। अहमेकवारं जालस्थानम् अस्माकं गणे स्थापयामि, अनन्तरमपि भवन्तः किं पश्यन्तु। कः प्रश्नः? नाम सहस्राणि इति वदन्ति खलु, तत् सहस्राणि बहुवचनं भवति। कुत्र एतत् श्रूयते नाम सहस्राणि? कस्मिंश्चित् श्लोके अस्ति किल? श्लोके अस्ति। सः श्लोकः स्मर्यते वा? नाम सहस्राणि, नाम सहस्राणि, नाम सहस्राणि। ललिता सहस्रनामम् अथवा विष्णुसहस्रनामं कुत्रापि सहस्रनामस्तोत्रे पीठिकायां प्रायशः पीठिकायाम् आगच्छति वा? नाम सहस्राणि कोऽपि स्मरति वा मूलश्लोकम्? नाम सहस्राणि। अस्तु, चिन्ता नास्ति। इदानीम् अहं तस्य उत्तरं वदामि। तत् जालस्थानं कुत्र आगच्छत्? अस्तु, ಧ್ಯಾನಶ್ಲೋಕದಲ್ಲಿ ಬರುತ್ತಾ ಸರ್ ಅದು? विष्णु सहस्र, विष्णु सहस्रनाम संस्कृत महोदय ज्ञातम् एतत् रुद्र प्रश्नायाम् आगच्छति।
सहस्राणि सहस्रशो ये भूम्यामिति। तत्तु वेदविषये मास्तु, तत्र वेदे इदानीं अन्ये नियमाः तदेव भवन्ति। ज्ञातं। एतद् अस्तु अस्तु। अन्यविषयः। सहस्रनामानि, विष्णुसहस्रनामानि अत्रापि नास्ति, चिन्ता नास्ति। अहं किं वक्तुकामः इत्युक्ते शतशब्दमेव दर्शयामि। अस्तु, सहस्रशब्दमेव दर्शयामि। सहस्रम् इति अस्ति। इदानीं प्रथमा विभक्तिः द्विवचने किं रूपं भवेत्? सहस्रे किल? सहस्रं सहस्रे, फलं फले फलानि। सहस्रे इत्यस्य कः अर्थः? 2000 इति भवति। 2 into 1000 द्विवचनम् अस्ति किल? सहस्रं सहस्रं। यदि अहं द्विवारं वदामि तर्हि सहस्रं सहस्रं संकलनम्, अडिशन् कर्तव्यं। 1000 + 1000 किं भवति? 2000। तदेव द्विवचनं। द्विवारं वदामि द्विवचनं 2000। सहस्रे इति 2000। सहस्राणि, सहस्रं सहस्रं सहस्रं। त्रिवारं वदामि चेत् तद् बहुवचनं भवति। अथवा सहस्रं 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 सहस्रं। चतुर्वारं वदामि चेदपि तत् बहुवचनं, बहुवारं वदामि। सो 3 or more than 3 इति सहस्राणि इत्युक्ते 3000 इति अर्थः भवति। तर्हि शतं शते शतानि इत्यपि रूपाणि सन्ति, किन्तु तदा 100 इति अर्थः न भवति। शते नाम 200, शतानि नाम 300 or more इति अर्थः भवति। अर्थ आಯ್ತಾ? आं महोदय। इदानीं 20 इति तत्र ಹಾಗಿದ್ರೆ 300 ಅಂತ ಹೇಳೋಂಗಿಲ್ವಾ ಸರ್? ಅದು 300 ಅಂದ್ರೆ ಹಂಗೂ ಹೇಳ್ಬೋದು, ಬೇರೆ ಬೇರೆ ರೀತಿಯಲ್ಲಿ ಹೇಳ್ಬೋದು ನಾವು. ಓಕೆ, ಇವಾಗ 30 ಅಂತ ಇದೆ. 30 इति स्त्रीलिंगं पदं तकारान्तं। द्विवचने किं रूपं भवति? त्रिंशते ಅಂತ. ಇದು ಸ್ತ್ರೀಲಿಂಗ ಅಲ್ವಾ, ಸ್ವಲ್ಪ ಡಿಫರೆಂಟ್ ಆಗಿರುತ್ತೆ. 30 ತ್ರಿಂಶತೌ ಅಂತ ಬರುತ್ತೆ. 30 वाक् वाचौ वाक् वाचौ वाचः। राधिका भगिनी, वाक् शब्दः अंगे अल्वा? वाक् वाचौ वाचः। सम्यक् न जानामि महोदय। एवं वा? तर्हि तकारान्त शब्दः स्त्रीलिङ्गे, तकारान्त शब्दः स्त्रीलिङ्गे। अत्र ओकारान्त झकारान्त टकारान्त तकारान्त। I have selected तकारान्तः स्त्रीलिङ्गं। पश्यामः। त्रिवृत् 30 इति अत्र अस्ति। 30 तकारान्तः स्त्रीलिङ्गः। 30 इति संख्याविशेषः। 30 त्रिंशतौ त्रिंशतः। अत्र द्विवचने अपि रूपाणि दर्शितानि, किन्तु कः अर्थः? 30 नाम 60 ಅಂತ, षष्टिः इति अर्थः। 30 नाम 90 नवतिः अथवा तस्याः अधिका संख्या, 90 or more इति अर्थः। अवगतं वा? अतः संख्याविषये एकः उत्तमः ग्रन्थः अस्ति। यः संख्याविषये सम्यक् ज्ञानं प्राप्तुम् इच्छन्ति तर्हि संस्कृतभारती .in एकं ग्रन्थं दर्शयामि। इंग्लिश भवतु, वेर इस् अवर् बुक् स्टोर् भवतु। संख्या अय्य नंबर्स अय्य अस्तु। छात्रेभ्यः पुस्तकानि, छात्रेभ्यः पुस्तकानि
अत्र अस्ति ग्रन्थं दर्शयामि वैचारिकं नवदस्नाटकम् संख्याप्रपञ्चः इति एषः ग्रन्थः अस्ति। अस्य ग्रन्थस्य लेखकः अस्ति जनार्दन हेगडे वर्यः एव। मूल्यमस्ति 50 रूप्यकाणि एव। अत्र एते विषयाः चर्चिताः सन्ति। दूरवाणी संख्या कथनं कथं कर्तव्यं, हाउ टू टेल फोन नंबर इन संस्कृतम, देन हाउ टू टेल almost 20, approximately 20, about 20. We said no, ಎಷ್ಟು ಜನ ಇದಾರಪ್ಪ, ಅಂದಾಜು ಒಂದು 20 ಜನ ಇರಬಹುದು ಅಮ್ಮ. We tell like that. Sanskritena, how to tell that. Then how to tell time in Sanskritam. So everything about Sanskrit numbers is covered in this particular book. Sankhya Prapanchaha. Exercises are also there, answers are also there. So how to use numbers. Uttamaha Grantaha. Yada bhavantaha aksharam agrima avasare गमिष्यन्ति तदा अस्य ग्रन्थस्य क्रयणं कुर्वन्तु। संख्या विषये भवतां ज्ञानं स्पष्टं भविष्यति। अस्तु, पुनः ರಘುದೇವೇಂದ್ರ ಸರ್, ಅದು ಏನಾದ್ರೂ ಪುಸ್ತಕಗಳು ಆನ್ಲೈನ್ ನಲ್ಲೂ ತರಿಸ್ಕೊಳ್ಬಹುದಾ? ಇಲ್ಲಿ ನೀವು ಆನ್ಲೈನ್ ಅಲ್ಲಿ ತರಿಸ್ಕೋಬಹುದು, ಬಟ್ ಏನಂದ್ರೆ ಇದಾಗುತ್ತೆ, ಸ್ವಲ್ಪ ಕೊರಿಯರ್ ಚಾರ್ಜಸ್ ಆಡ್ ಮಾಡ್ತಾರೆ. ಬಟ್ ಪರವಾಗಿಲ್ಲ, ಅವಾಗ ಏನ್ ಮಾಡಿ, ಒಂದೇ ಒಂದು ಪುಸ್ತಕ ತರಿಸ್ಕೋಬೇಡಿ. ನಿಮ್ಗೆ ಬೇಕಾಗಿರೋದು 4-5 ಪುಸ್ತಕ ಬಂಚ್ ಮಾಡ್ಕೊಂಡು ನೀವು ಆನ್ಲೈನ್ ಇಲ್ಲೇ ಆರ್ಡರ್ ಮಾಡ್ಕೋಬಹುದು. ಆಡ್ ಟು ಕಾರ್ಟ್, ಬೈ ನೌ ಅಂತ ಮಾಡಿದ್ರೆ ಲಾಗಿನ್ ಮಾಡ್ಕೊಂಡೆಲ್ಲ ಯು ಕ್ಯಾನ್ ಪರ್ಚೇಸ್. ಯು ಡೋಂಟ್ ಹ್ಯಾವ್ ಟು ಕಮ್ ಟು ಅಕ್ಷರಂ ಸಾಕ್ಷಾತ್. अस्तु, इदानीं रघुदेवेन्द्रयोः युद्धं प्रति गच्छामः पुनः। तस्मात् बहु दूरं वयम् आगतवन्तः। अस्तु, तर्हि संख्याविषये किञ्चित् ज्ञानं प्राप्तम्। 1,100 इत्युक्ते एकेन ऊनं शतं, 1 less than 100 इति 99, नवनवतिः इति अर्थः। अस्तु, अग्रे पठामः। अग्रे मेघना भगिनी पठतु कृपया। परिच्छेदद्वयं, 2 paragraphs, परिच्छेदद्वयं पठतु। तदा तत्र वसिष्ठस्य नन्दिनी धेनुः आगतवती। सा अनुग्रहं कृतवती। तेन पूर्वदिशायाम् इन्द्रः दृष्टः। रघुः इन्द्रम् उद्दिश्य अवदत्, देवेन्द्र, त्वं देवेषु प्रथमः। अश्वस्य अपहरणं हीनं कार्यम्। इदं त्वया न कर्तव्यं, तव अपकीर्तिः भवति। अश्वं त्यज इति। इन्द्रः रघुं दृष्ट्वा राजकुमार किं महोदय? राजकुमार मास्तु, राजकुमार, हिंदी मास्तु। ओ, राजकुमार। राजकुमार, कीर्तिः एव मुख्या। अहम् एकः शतक्रतुः इति प्रसिद्धः। अन्यः शतक्रतुः लोके नास्ति। यदि तव जनकः 100 अश्वमेधान् करोति तर्हि सः शतक्रतुः भवति। अतः अहम् अश्वम् अपहृतवान् इति अकथयत्। पर्याप्तम्। इदानीं प्रश्नस्य अवकाशः। क्रतुः नाम किं? क्रतु शब्दस्य कः अर्थः?
ಅಂದ್ರೆ ಯಹ ಕರೋತಿ ಕರ್ಮ ಸಹ ಮಾಡು. ಹಾ ಏಕ ಅದು ರಾಧಿಕಾ ರೂಪಲಕ್ಷ್ಮಿ ಭಗಿನಿ ವದತು ಕ್ರತುಃ ನಾಮ ಕಿಂ? ಅಂದ್ರೆ ಶತಕ್ರತು ಅಂದ್ರೆ 100 ಅಲ್ಲಿ ಶತಕ್ರತ್ 100 ಯಜ್ಞ ಅಂತನ ಸರ್? ಹಾ ಕ್ರತುಃ ನಾಮ ಯಜ್ಞಃ. ಇಂದ್ರಃ ಶತಕ್ರತುಃ अस्ति. शतक्रतुः नाम यः शतं क्रतून् कृतवान् सः शतक्रतुः इति. ಇವಾಗ ಹೇಳ್ತೀವಲ್ವಾ, ಓ ಸಚಿನ್ ತೆಂಡೂಲ್ಕರ್ ಅಪ್ಪ ಅವನು 3 ಸೆಂಚುರಿ ಹೊಡೆದಿರೋವನು, ಸುಮಾರು ವರ್ಷ ಡಬಲ್ ಸೆಂಚುರಿ 3 ಸೆಂಚುರಿ ಅಂತದ್ದು ಯಾರ ಅಷ್ಟು ರನ್ಸ್ ಮಾಡ್ತಾರೋ ಅವ್ರಿಗೆ ಅದೇ ಟೈಟಲ್ ಬಂದ್ಬಿಡುತ್ತೆ. ಓ ಇವ್ನು ಡಬಲ್ ಸೆಂಚುರಿ ಹೊಡೆದಿರೋನ್ ಬರ್ತಾ ಇದ್ದಾನಪ್ಪ ಇಂದ್ರ, ಓ 100 ಯಜ್ಞ ಮಾಡಿರೋನಪ್ಪ. ಶಂಕರಾಚಾರ್ಯರು ಓ 3 ಸಲಿ 4 ಸಲಿ ದೇಶ ಅಟನ ಮಾಡಿದಾರಪ್ಪ. ನಾವ್ ಹೇಳ್ಕೊಂತೀವಿ, ಓ ವರ್ಲ್ಡ್ ಟೂರ್ 2 ಸಲಿ ಹೋಗಿದ್ದಾನಪ್ಪ, ಕಾಶಿಗೆ 4 ಸಲಿ ಬಂದಿದ್ದಾನಪ್ಪ. ಆತರ ಇರುತ್ತಲ್ವಾ, ಲೆಕ್ಕ ಹಾಕಿ ಜನರು ಮಾತಾಡ್ಕೊಳ್ತಾರಲ್ವಾ. ಅತ ಶತಕ್ರತುಃ ನಾಮ ಏಷಃ ಇಂದ್ರಃ ಶತವಾರಂ ಕ್ರತುಂ ಯಜ್ಞಂ ಕೃತವಾನ್ ಇತಿ ಸಹ ಶತಕ್ರತುಃ. ನ ತು ಸಾಮಾನ್ಯಃ ಯಜ್ಞಃ ಅಶ್ವಮೇಧ ಯಜ್ಞಃ. ಯಜ್ಞೇಷು ಅಶ್ವಮೇಧಃ ಇತಿ ಸರ್ವೇಷು ಯಜ್ಞೇಷು ಅಶ್ವಮೇಧ ಯಜ್ಞಸ್ಯ ಪ್ರಾಧಾನ್ಯಂ ಅಧಿಕಂ ವರ್ತತೆ. ತಾದೃಶಂ ಅಶ್ವಮೇಧ ಯಜ್ಞಂ ಶತವಾರಂ ಆಹೃತವಾನ್ ಅಯಂ ಇಂದ್ರಃ ಇತಿ ಸಹ ಶತಕ್ರತುಃ ಇತಿ ಪ್ರಸಿದ್ಧಃ ಸಂಜಾತಃ. ಅಸ್ತು. अश्वमेधयज्ञस्य कर्ता कः अस्ति? दिलीपः वा रघुः? कः करोति शतम्? अत्र किं लिखितमस्ति? दिलीपः. तर्हि रघोः किं कार्यमस्ति तत्र? अश्वस्य रक्षणम्. अश्वस्य पुनरा आनयनं रघोः कर्तव्यमस्ति. सः किन्तु पट्टाभिषेकं किं पट्टाभिषेकं कृतवान् तर्हि? सः पट्टाभिषेकं दिलीपः रघुकुमारस्य पट्टाभिषेकं करोति. तदनन्तरं इदानीं पट्टाभिषेकः नाम उत्तमः प्रश्नः. यौवराज्येन संयोक्तुम् इति अर्थं भवति वा महोदय? सः अपि अर्थः स्यात्. वेदर् हि हस् यौवराज्येन इत्युक्ते तत्र प्रिन्स् रूपेण वा इति. रघोः कर्तव्यम् अस्ति अश्वरक्षणम्. Who did that 100 Ashwamedha Yajna, Raghu or Dileepa? दिलीपः एव इति दृश्यते महोदय. Who did 100 Ashwamedha Yajnas? Raghu or Dileepa? दिलीपः एव कृतवान्. Then maybe he was किं पट्टाभिषेकं he did for Raghu as a crown prince इति स्यात्. Not as Chakravarti but as crown prince, and transferring most of the responsibilities of administration, the Rajyabharam Lagum Kartum. ಬಟ್ ಇನ್ನೂ ಒಂದ್ಸರಿ ಲವಕುಶ ಮಧ್ಯದಲ್ಲಿ ಬರ್ತಾರಲ್ಲ ಸರ್, ಆವಾಗ ಅದೂನು ಅಶ್ವಮೇಧ ಯಜ್ಞನೇ ಅಲ್ವಾ? ಅದು ಅಶ್ವಮೇಧ ಯಾಗ. ಎಲ್ಲೆಲ್ಲಿ ಕುದುರೆ ಇರುತ್ತೋ ಅದು ಅಶ್ವಮೇಧ ಯಾಗನೇ. ಧರ್ಮರಾಜः अपि करोति. युद्धात् अनन्तरं धर्मराजः अपि करोति अश्वमेध यज्ञम्, अथवा युद्धात् पूर्वमेव. युद्धात् पूर्वमेव. तत्तु राजसूय यज्ञः वा? ಇಲ್ಲ ಸರ್, ಅದೂನು ವಿಶ್ವಜಿತ್ ಯಾಗ. ವಿಶ್ವಜಿತ್ ಯಾಗ ಮಾಡುವುದು ಈ ನಚಿಕೇತ ಅವ್ರ ತಂದೆ. ಅವರು ವಿಶ್ವಜಿತ್ ಯಾಗ ಮಾಡೋದು ಅದು ಕಠೋಪನಿಷದಲ್ಲಿ ಬರುತ್ತೆ. ಯುದ್ಧದ ನಂತರ ರೂಪಲಕ್ಷ್ಮಿ ಭಗಿನಿ ಯುದ್ಧದ ನಂತರ ಮಾಡೋದಲ್ವಾ ಯುಧಿಷ್ಠಿರ?
तत्तु राजसूययागः भगिनी। ಇಲ್ಲ, ರಾಜಸೂಯಯಾಗ ಧರ್ಮರಾಜ ಯುದ್ಧಾತ್ ಪೂರ್ವಂ ಕರೋತಿ ಇತಿ पश्चादेव यदा सः राजा भवति तदेव। तदा एव वा? अस्तु अस्तु। अत्र महोदय अष्टमवाक्येन एतत् स्पष्टं भवति, दिलीपेन अश्वमेधयागाय यागाश्वाः प्रेषिताः। तत्र स्पष्टं लिखितम् अस्ति, यागाश्वाः। सत्यं, दिलीपेन प्रेषिताः। अष्टमे वाक्ये। सो दिलीपः एव कृतवान् यागम्, अश्वमेधयागम्। ಹಾಗಿದ್ರೆ ಶ್ರೀರಾಮಚಂದ್ರರು ಆನಂತರ ಮಾಡೋದು ಅಲ್ವಾ ಸರ್ ಅದು? ಶ್ರೀರಾಮಚಂದ್ರः अपि अश्वमेधयागं कृतवान्। पुत्रयोः किम् उत्पत्त्यनन्तरं, जन्मान्तरं, जन्मनः अनन्तरं, पुत्रयोः जन्मनः अनन्तरं। ಬಟ್ ಇನ್ನೊಂದು ಪ್ರತೀತಿ ಇದೆ ಅಲ್ಲ ಸರ್, ಅದು ದಶರಥನು ಪುತ್ರ तत्र पुत्र कामेष्टि यागः इति सः भिन्नः। कुरुक्षेत्र युद्धानन्तरं युधिष्ठिरः अश्वमेधयागं कृतवान् इति। किन्तु सः त्रिवारं करोति, एकदा एव सः अश्वमेधयागं करोति युधिष्ठिरः, किन्तु प्रतिमन्त्रं त्रिवारम् उच्यते तस्मिन् यागे। तेन सः एव यागः त्रिवारं कृतः इति परिगणितः भवति। तत्र कारणत्रयं भवति। इदानीं बहूनां मरणं सञ्जातं युद्धे इति सः बहुधा दुःखेन खिन्नः भवति युधिष्ठिरः युद्धानन्तरम्। अतः सः बहुवारम् अश्वमेधयागं प्रायश्चित्तरूपेण कर्तुम् इच्छति, त्रिवारं वा कर्तुम् इच्छति। तदा तत्र सभायां चर्चा भवति, त्रिवारं पृथक्तया एकवारं कृत्वा पुनः द्वितीयवारं कृत्वा तदनन्तरं तृतीयवारं कर्तव्यं वा, नो चेत् एकदा एव प्रतिमन्त्रं त्रिवारम् उच्यते चेत् तदपि त्रिवारं कृतम् इति परिगण्यते वा इति चर्चा भवति। तदा साक्षात् श्रीकृष्णः एव अङ्गीकरोति, प्रतिमन्त्रं त्रिवारं तत्र ऋत्विजः वदन्तु, तेन अश्वमेधयागः त्रिवारं कृतः इति परिगणितः भवति। त्रिवारं कृतस्य अश्वमेधयागस्य फलं प्राप्यते इति साक्षात् श्रीकृष्णः तत्र अनुमतिं सूचयति। अतः त्रिवारं भवति। पठितं मया अन्यत्र कुत्रचित्। पूर्वं सः युद्धात् पूर्वं यदा सः इन्द्रप्रस्थ इति स्थाने आसीत्, तदा सः राजसूययज्ञं करोति। तदा एव सः सर्वान् कौरवान् अपि आह्वयति। तदा तत्र कौरवाणाम् अपमाननं सञ्जायते। तदनन्तरं धर्मराजः एव आह्वानं करोति द्यूतक्रीडार्थं। तदनन्तरं सर्वे जानन्ति कथा। तदा राजसूययज्ञः, अत्र अश्वमेधयज्ञः। यदा मनश्शान्तिः प्राप्तव्या तदा अश्वमेधयागः क्रियते इति मया श्रुतम्। अश्वः भवति चाञ्चल्यस्य प्रतीकम्। अश्वः चाञ्चल्यस्य प्रतीकम्, that which indicates चञ्चलत्वं। अश्वमेधा इति बुद्धिः। यदि बुद्धिः स्थिरा भवितव्या चेत् तदा अश्वमेधयागः क्रियते इति अन्तरार्थः अस्ति। अतः सः किं चलितः अभवत् धर्मराजः युद्धात् परं, तस्य बुद्धिस्थैर्यं नासीत् इत्यतः अश्वमेधः करणीयः प्रायश्चित्तेन इति सङ्कल्पः स्वीकृतः आसीत्। अग्रे पठामः वा? इदानीं राधिका भगिनी। रघु इदं वचनं शस्त्रं गृह्यताम् इति वदत्। रघुदेवे
देवयोः भीकरं युद्धं जातं। रघुः बाणं गृहीतवान् क्षिप्तवान् च। इन्द्रस्य भुजे चिह्नं जातम्। इन्द्रः कुपितवान्। वज्रायुधेन रघुं ताडितवान्। रघुः भूमौ पतितवान्। क्षणे एव उत्थितवान् च। पूरयतु। आमामां पूरयतु। रघुकुमारस्य पराक्रमेण इन्द्रः सन्तुष्टवान्। इन्द्रः वरं पृच्छ। अश्वं तु न ददामि इति अकथयत्। रघुः अश्वं विना अपि यागः पूर्णः भवतु, यागफलं च भवतु इति प्रार्थितवान्। इन्द्रः तथास्तु इति वरं दत्तवान्। सन्तुष्टः रघुः राजधानीं प्रत्यागतवान्। कथाभागे कथाविषये प्रश्नाः सन्ति चेत् तेषाम् उत्तरं वक्तुं नाहं समर्थः। भाषाविषये पदस्य विषये, शब्दस्य विषये, वाक्यस्य विषये संशयाः सन्ति चेत् पृच्छन्तु। क्षम्यतां महोदय, तत्र अत्र यदि आग्रहः शस्त्रं गृह्यताम्, एतस्य अर्थं किम्? आग्रहः अस्ति चेत् इति वा? यदि आग्रहः अस्ति चेत् शस्त्रं गृह्यताम्। शस्त्रं गृह्यतां नाम युद्धार्थं सज्जः भवतु इति। अस्तु महोदय। तदनन्तरम् एकं वाक्यमस्ति, रघुदेवेन्द्रयोः भीकरं युद्धं जातम् इति। अधुना एतद् वाक्यं पठित्वा युद्धशब्दस्य किं लिङ्गम् अस्ति इति ज्ञायते वा? नपुंसकलिङ्गं। पूर्वमेव युद्धशब्दस्य लिङ्गं भवती जानाति स्म अथवा वाक्यं पठित्वा भवती ज्ञातवती वा? वाक्यं पठित्वा। तत् कथं नपुंसकलिङ्गम् इति निर्णयं करोति भवती? जातम् इति नपुंसकलिङ्गम् अस्ति। एतत् कर्तृशब्दम् अवलम्बते। अतः का विभक्तिः? प्रथमा विभक्तिः एव। यदि प्रथमा विभक्तिरूपं युद्धम् इति अस्ति तर्हि अवश्यं तत् नपुंसकलिङ्गमेव भवेत्। रूपलक्ष्मी भगिनी, अत्र कर्मणि अस्ति वाक्यं। कर्मणि नास्ति, कर्तरि एव अस्ति। युद्धम् अभवत् इति। ಇವಾಗ ಯುದ್ಧಂ ಅಭವತ್ ಅಂತ ವಾಕ್ಯ ಹೇಳಿದ್ರೆ ಆವಾಗ ಯುದ್ಧ ಶಬ್ದದ ವಿಭಕ್ತಿ ಏನಾಗಿರ್ಬೇಕು? ಆನಂದಃ ಅಭವತ್, ದುಃಖಂ ಅಭವತ್, ಸಂತೋಷಃ ಅಭವತ್, ಯುದ್ಧಂ ಅಭವತ್. ಈ ವಾಕ್ಯಗಳಲ್ಲಿ ಆನಂದಃ, ಸಂತೋಷಃ, ಯುದ್ಧಂ ಈ ಪದಗಳದ್ದು ವಿಭಕ್ತಿ ಏನು? ಪ್ರಥಮ ವಿಭಕ್ತಿ. ಸೊ ಇದೂನು ಯುದ್ಧಂ ಜಾತಂ ಅಂದ್ರೆ ಪ್ರಥಮ ವಿಭಕ್ತಿ. ಪ್ರಥಮ ವಿಭಕ್ತಿಯಲ್ಲಿ ಯುದ್ಧಂ ಅಂತ ಅನುಸ್ವಾರ ಸಹಿತ ರೂಪ ಇದೆ. ಯಾವ ಶಬ್ದಕ್ಕೆ ಪ್ರಥಮ ವಿಭಕ್ತಿದಲ್ಲಿ ಅನುಸ್ವಾರ ಸಹಿತ ರೂಪ ಬರುತ್ತೆ? ಪುಲ್ಲಿಂಗ ಶಬ್ದಕ್ಕೆ ಆತರ ಇರುತ್ತಾ ಪ್ರಥಮ ವಿಭಕ್ತಿಯಲ್ಲಿ? ನಪುಂಸಕಲಿಂಗ. ಆ ರೀತಿ ನಾವು ಲಿಂಗ ಜ್ಞಾನನ್ನು ಬಳಸ್ಕೋಬೇಕು. ವಾಕ್ಯ ಪಠನ ಸಮಯೇವ ಓ ಯುದ್ಧ ಶಬ್ದः ನಪುಂಸಕಲಿಂगे इति अस्माकं तत्र ज्ञानं भवति. इदानीम् इतोपि एकं वाक्यमस्ति, इन्द्रस्य भुजे चिह्नं जातम्. इदानीं चिह्न शब्दस्य किं लिङ्गम्? ನಪುಂಸಕಲಿಂಗಂ. ಈಗ ಸೊ ಓದ್ತಾ ಇರ್ಬೇಕಾದ್ರೆ ಪದಗಳದ್ದು ಲಿಂಗ, ಎಲ್ಲಾ ಪದಗಳದ್ದು ಲಿಂಗ, we will not be able to know the lingam of all the words. But as we keep
interacting, when we see any word in its prathama vibhakti, then seeing the form, we have to then conclude, oh, this is napumsakalingam padam iti nam manasalli it has to get registered. महोदय इन्द्रस्य भुजे छिन्नं जातं कर्मणि प्रयोग नैव नैव बालकस्य मनसि सन्तोषः अभवत्, कर्तरि प्रयोगः एव. ಅಲ್ಲ ನೀವೊಮ್ಮೆ ಹೇಳಿದ್ರಲ್ಲ ಮಹೋದಯ ಷಷ್ಠಿ ವಿಭಕ್ತಿಯಲ್ಲೂ ಬರ್ತದೆ ಅಂತ. आम् आम्, तत्र कर्तरि अपि षष्ठी शक्यते. ओके अस्तु, इदानीम् अग्रे गच्छामः. अत्र किञ्चित् प्रश्नोत्तरं कृत्वा अद्यतनं पाठं समापयामः. दिलीपः किं कर्तुम् अपेक्षितवान्? अहं नाम वदामि, सः जनः एव उत्तरं वदेत्. मेघना भगिनी, दिलीपः किं कर्तुम् अपेक्षितवान्? दृष्ट्वा अपि वक्तुं शक्यते. दिलीपः तस्य राज्यभारं लघुं कर्तुम् अपेक्षितवान्. Instead of using tasya, it is more nice to say swasya. Swasya will mean one's own self. Tasya will mean his. His in Sanskritam will mean third person. Whose? Then again question will come. Whose is it? Swasya. Good. Pratibha Bhagini. Indraha kasyaha anugrahena drishtah? इन्द्रः नन्दिनी धेनोः अनुग्रहेण दृष्टः. उत्तमं. रूपालक्ष्मी भगिनी, इन्द्रम् उद्दिश्य रघुराजस्य वचनं किम्? इन्द्रम् उद्दिश्य रघुराजस्य वचनं थर्ड पैराग्राफ मध्ये अस्ति. सेकेंड पैराग्राफ द्वितीये परिच्छेदे अस्ति. रघुः इन्द्रं भवति. यू वांट टू टेक द कॉल? इट्स ओके, आई विल आस्क राधिका भगिनी टू टेल द आंसर. No sir, I just declined it. My husband is getting the call again. अस्तु अस्तु, चिन्ता नास्ति. तद् ಎರಡನೇ ಪ್ಯಾರಾಗ್ರಾಫ್ ಅಲ್ಲಿ ಇದೆ. ರಘುಃ ಇಂದ್ರಂ ಉದ್ದಿಶ್ಯ. ಇಂದ್ರಃ ಸಿಕ್ತಾ ಅದು? ಅದು ತ್ವಂ तदेव तद्वाक्यमेव, तत् सम्पूर्णं वाक्यं लेखनीयं. रघुः इन्द्रं उद्दिश्य अवदत्, देवेन्द्र त्वं देवेषु प्रथमः, अश्वस्य अपहरणं हीनं कार्यम्, इदं त्वया न कर्तव्यं, तव अपकीर्तिः भवति, अश्वं त्यज इति उत्तरम् अस्ति. साधु. अन्तिमः प्रश्नः राधिका भगिनी. इन्द्रः कं वरं दत्तवान्? अश्वं विना अपि यागः पूर्णः भवतु, यागफलं च भवतु इति इन्द्रः वरं दत्तवान्. इन्द्रः कस्मै वरं दत्तवान्? रघोः कस्मै? इन्द्रः कस्मै वरं दत्तवान्? उत्तरं सम्यक् अस्ति, किन्तु विभक्तिरूपं सम्यक् नास्ति. रघवे इति भवति वा महोदय? रघवे वरं दत्तवान्. इन्द्रः रघवे वरं दत्तवान्. रघवे इति चतुर्थी विभक्तिः. रघु शब्दस्य गुरवे, गुरुः गुरवे, रघुः रघवे इति चतुर्थी विभक्तिः. अस्तु, अत्र अस्माकं पाठस्य समाप्तिः भवतु. श्वः अपि अस्माकं पाठः अस्ति, 2 आरम्भः भवति.
अग्रे अन्वयक्रमम् इत्यादिकं श्वः एतं पाठं समापयितुं प्रयत्नं कुर्मः। नैव नैव श्वः आदौ छात्राणां प्रस्तुतिः आदौ भवति, तदनन्तरं यदि समयः अवशिष्यते चेत् अहम् अग्रे पाठयिष्यामि। ओके, मङ्गलश्लोकं वदामि। कोऽपि अन्यः प्रश्नः अस्ति वा? Today's internet connection was okay, good, or any breaks were happening? It was सम्यक् perfect. आसीत् महोदय। अस्तु, कोऽपि अन्यः संशयः प्रश्नः किमपि प्रष्टव्यं नो चेत् पाठस्य समाप्तिं करोमि। अस्तु, मङ्गलश्लोकं वदामि। ॐ सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। अहम् एकं साहाय्यम् इच्छामि। तत् किं साहाय्यम् इत्युक्ते, श्वः अद्य नागरत्ना भगिनी पाठे नासीत्, श्वः नागरत्ना भगिनी पाठार्थम् आगमिष्यति, किन्तु अद्य किं किम् अभवत् इति संक्षेपेण नागरत्ना भगिन्याः कृते वक्तव्यम्। श्वः पाठस्य आरम्भे, यदा पाठस्य आरम्भं कुर्मः तदा संक्षेपेण अद्य अस्माभिः किं किं पठितम् इति नागरत्ना भगिन्याः कृते श्वः वक्तव्यं, संस्कृतेन वक्तव्यम्। एतत् कार्यं कः करोति श्वः? वयं सर्वे कुर्मः महोदय। अस्तु, सर्वे किञ्चित् किञ्चित् वदन्तु, तदनन्तरं छात्राणां प्रस्तुतिः भवतु। अस्तु, शुभरात्रिः। धन्यवादाः मित्राणि। धन्यवादाः महोदय। धन्यवादाः महोदय। राम राम। राम राम।